ॐ नमो भगवते श्रीरमणाय। श्रीरमणसुप्रभातम्। श्रीमत्सुन्दरसुन्दर्योः सुपुत्ररमणप्रभो उत्तिष्ठ ऋषिशार्दूल कर्तव्यं लोकमङ्गलम्। श्रीमत्सुन्दरसुन्दर्योः सुपुत्ररमणप्रभो उत्तिष्ठ ऋषिशार्दूल कर्तव्यं लोकमङ्गलम्। उत्तिष्ठो उत्तिष्ठ भगवन्नावर्तनगरोद्भव उत्तिष्ठाशेषरमण भक्तानां मङ्गलं कुरु। उत्तिष्ठो उत्तिष्ठ भगवन्नावर्तनगरोद्भव उत्तिष्ठाशेषरमण भक्तानां मङ्गलं कुरु। रौतीहपक्षिनिवः परितो मयूराः त्वद्रूपसन्निधिवियोगवशादिवैव त्वामाह्वयन्ति पशवो निजगोष्ठकोणात् आनन्दचिद्रमणभो तव सुप्रभातम्। रौतीहपक्षिनिवः परितो मयूराः त्वद्रूपसन्निधिवियोगवशादिवैव त्वामाह्वयन्ति पशवो निजगोष्ठकोणात् आनन्दचिद्रमणभो तव सुप्रभातम्। श्रोश्रूयते निगमपाठरवः समन्तात् विद्यार्थिनां सकलवेदविदां द्विजानां प्रातः प्रदक्षिणपरास्तव भक्तवर्याः आनन्दचिद्रमणभो तव सुप्रभातम्। श्रोश्रूयते निगमपाठरवः समन्तात् विद्यार्थिनां सकलवेदविदां द्विजानां प्रातः प्रदक्षिणपरास्तव भक्तवर्याः आनन्दचिद्रमणभो तव सुप्रभातम्। बाल्यात् सुवर्णकरनाम तव प्रसिद्धम् अद्यापि यच्छसि तथा शरणागतेभ्यः वाञ्छाधिकं फलमयाचितमेव यस्त्वम् आनन्दचिद्रमणभो तव सुप्रभातम्। बाल्यात् सुवर्णकरनाम तव प्रसिद्धम् अद्यापि यच्छसि तथा शरणागतेभ्यः वाञ्छाधिकं फलमयाचितमेव यस्त्वम् आनन्दचिद्रमणभो तव सुप्रभातम्। लीलागृहीतमरणात्मकभावमूलः प्राप्तस्तदैव सहसा परमात्मबोधम् मीनाक्ष्यपाङ्गकृपया मधुरानगर्याम् आनन्दचिद्रमणभो तव सुप्रभातम्। लीलागृहीतमरणात्मकभावमूलः प्राप्तस्तदैव सहसा परमात्मबोधम् मीनाक्ष्यपाङ्गकृपया मधुरानगर्याम् आनन्दचिद्रमणभो तव सुप्रभातम्। भित्त्वा गृहादिकसुदुस्तरमोहजालम् शोणाचलेशचरणं शरणं प्रपन्नः कौमार एव भगवत्करलालितस्त्वम् आनन्दचिद्रमणभो तव सुप्रभातम्। भित्त्वा गृहादिकसुदुस्तरमोहजालम् शोणाचलेशचरणं शरणं प्रपन्नः कौमार एव भगवत्करलालितस्त्वम् आनन्दचिद्रमणभो तव सुप्रभातम्। पाताललिङ्गविवरे भगवन्नहो त्वम् दष्टश्च कीटमशकैस्तपयन् शरीरम् स्वात्मैकबोधनिरतो हतदेहबुद्धिः आनन्दचिद्रमणभो तव सुप्रभातम्। पाताललिङ्गविवरे भगवन्नहो त्वम् दष्टश्च कीटमशकैस्तपयन् शरीरम्
स्वात्मैकबोधनिरतो हतदेहबुद्धिः आनन्दचिद्रमणभो तव सुप्रभातम्। वासकृतो हि भवता विविधस्थलेषु स्कन्दाश्रमादिषु तथा विकृताक्षनाम्नि किं त्वं ध्रुवस्य भगवन्न परावतारः आनन्दचिद्रमणभो तव सुप्रभातम्। वासकृतो हि भवता विविधस्थलेषु स्कन्दाश्रमादिषु तथा विकृताक्षनाम्नि किं त्वं ध्रुवस्य भगवन्न परावतारः आनन्दचिद्रमणभो तव सुप्रभातम्। कोऽहं विचारनिरतः प्रथमं भवत्वं नाहं शरीरमिति निश्चितबुद्धियुक्तः सोऽहं प्रबोधयसि ते चरणानुरक्तान् आनन्दचिद्रमणभो तव सुप्रभातम्। कोऽहं विचारनिरतः प्रथमं भवत्वं नाहं शरीरमिति निश्चितबुद्धियुक्तः सोऽहं प्रबोधयसि ते चरणानुरक्तान् आनन्दचिद्रमणभो तव सुप्रभातम्। श्रीकाव्यकण्ठबिरुदासमलङ्कृतः सन् अभ्यागतः सकलवैदिकशास्त्रवेत्ता धन्यो भवत्तव मधुस्रवदीक्षणेन आनन्दचिद्रमणभो तव सुप्रभातम्। श्रीकाव्यकण्ठबिरुदासमलङ्कृतः सन् अभ्यागतः सकलवैदिकशास्त्रवेत्ता धन्यो भवत्तव मधुस्रवदीक्षणेन आनन्दचिद्रमणभो तव सुप्रभातम्। स्कन्दान्यनामविदितः कविसार्वभौमः निर्माय सद्गुरुविनिर्गतवाणिमाला सद्यस्त्वदीयकरुणोदयसिक्तगात्रः आनन्दचिद्रमणभो तव सुप्रभातम्। स्कन्दान्यनामविदितः कविसार्वभौमः निर्माय सद्गुरुविनिर्गतवाणिमाला सद्यस्त्वदीयकरुणोदयसिक्तगात्रः आनन्दचिद्रमणभो तव सुप्रभातम्। गोकाकजन्तुभिरपि प्रणतैस्तवाङ्घ्रौ प्राप्ता गतिः प्रथितयोगिभिरप्यलभ्या को विस्मयस्वजननी गतिमुक्तिहेतौ आनन्दचिद्रमणभो तव सुप्रभातम्। गोकाकजन्तुभिरपि प्रणतैस्तवाङ्घ्रौ प्राप्ता गतिः प्रथितयोगिभिरप्यलभ्या को विस्मयस्वजननी गतिमुक्तिहेतौ आनन्दचिद्रमणभो तव सुप्रभातम्। व्यासो भवान् किमुत पार्थसखा च कृष्णः सद्दर्शनं च कृतवानुपदेशसारम् गीतापि ते विरचितानुपमप्रभावा आनन्दचिद्रमणभो तव सुप्रभातम्। व्यासो भवान् किमुत पार्थसखा च कृष्णः सद्दर्शनं च कृतवानुपदेशसारम् गीतापि ते विरचितानुपमप्रभावा आनन्दचिद्रमणभो तव सुप्रभातम्। नाहं हरिशिवगुरुर्न यतीश्वरोऽहम् हृत्कन्दरस्थरमणो ह्यरुणाचलेशः पीयूषनाथ यतिमाग भवान् कृपालुः आनन्दचिद्रमणभो तव सुप्रभातम्। नाहं हरिशिवगुरुर्न यतीश्वरोऽहम् हृत्कन्दरस्थरमणो ह्यरुणाचलेशः पीयूषनाथ यतिमाग भवान् कृपालुः आनन्दचिद्रमणभो तव सुप्रभातम्। संयान्त्याश्रमपदं कमनीयकीर्तिम्
त्वद्दर्शनोत्सुकतया विविधाश्च सिद्धाः बिभ्रन्ति ते खगमृगादिशरीरवेषम् आनन्दचिद्रमणवो तव सुप्रभातम् संयान्त्याश्रमपदं कमनीयकीर्तिम् त्वद्दर्शनोत्सुकतया विविधाश्च सिद्धाः बिभ्रन्ति ते खगमृगादिशरीरवेषम् आनन्दचिद्रमणवो तव सुप्रभातम् भ्रान्ता विभिन्नगुरुबोधितयोगमार्गाः श्रान्ताः प्रयत्नबहुलं तप आचरन्तः तेषां विचारणपथा ऋजुमार्गदर्शी आनन्दचिद्रमणवो तव सुप्रभातम् भ्रान्ता विभिन्नगुरुबोधितयोगमार्गाः श्रान्ताः प्रयत्नबहुलं तप आचरन्तः तेषां विचारणपथा ऋजुमार्गदर्शी आनन्दचिद्रमणवो तव सुप्रभातम् आकर्षिताः समुपयान्ति विदेशतोऽपि मौनेन बोधयसि किं कः आत्मतत्त्वम् नेच्छन्ति गन्तुमित एव गतैश्च मासैः आनन्दचिद्रमणवो तव सुप्रभातम् आकर्षिताः समुपयान्ति विदेशतोऽपि मौनेन बोधयसि किं आत्मतत्त्वम् नेच्छन्ति गन्तुमित एव गतैश्च मासैः आनन्दचिद्रमणवो तव सुप्रभातम् लीलागृहीतनरवेशतनुं भवन्तम् शोणाद्रिनाथमहसप्रियवत्सभूतम् वेत्तुं हि वास्तवतया कति वा समर्थाः श्रीशोणशैलभगवंस्तव सुप्रभातम् लीलागृहीतनरवेशतनुं भवन्तम् शोणाद्रिनाथमहसप्रियवत्सभूतम् वेत्तुं हि वास्तवतया कति वा समर्थाः श्रीशोणशैलभगवंस्तव सुप्रभातम् शक्त्यायुधं हि न च तेन मयूरवाहो गुप्तावतार भगवान् रमणापदेशः त्वं षण्मुखः शिवसुतो वदनेकधारी श्रीशोणशैलभगवंस्तव सुप्रभातम् शक्त्यायुधं हि न च तेन मयूरवाहो गुप्तावतार भगवान् रमणापदेशः त्वं षण्मुखः शिवसुतो वदनैकधारी श्रीशोणशैलभगवंस्तव सुप्रभातम् शोणो गिरिस्मरणमात्रविमोक्षहेतुः सार्थीकृतो भगवता रमणाभिधेन शोणाचलेशपदपद्मसमर्पितेन श्रीशोणशैलभगवंस्तव सुप्रभातम् शोणो गिरिस्मरणमात्रविमोक्षहेतुः सार्थीकृतो भगवता रमणाभिधेन शोणाचलेशपदपद्मसमर्पितेन श्रीशोणशैलभगवंस्तव सुप्रभातम् अत्याश्रमे विचरतः शुकवामदेवान् को वेत्ति किन्तु भगवान् रमणो हि दृष्टः प्रत्यक्ष एव समकालजनैरनेकैः श्रीशोणशैलभगवंस्तव सुप्रभातम् अत्याश्रमे विचरतः शुकवामदेवान् को वेत्ति किन्तु भगवान् रमणो हि दृष्टः प्रत्यक्ष एव समकालजनैरनेकैः श्रीशोणशैलभगवंस्तव सुप्रभातम् किं वारुणाचलविभूतिकृता च कान्तिः किं वाद्रिनाथरमणस्य तडित्प्रभैव कोऽयं प्रकाश इति वेत्तुमशक्तधीर्मे
श्रीशोणशैलभगवंस्तव सुप्रभातम्। किं वारुणाचलविभूतिकृता च कान्तिः, किं वाद्रिनाथरमणस्य तडित्प्रभैव, कोऽयं प्रकाशयति वेत्तुमशक्तधीर्मे, श्रीशोणशैलभगवंस्तव सुप्रभातम्। कूजन्ति पक्षिनिवहा मधुरैः स्वनैस्त्वां, भ्राजन्ति पद्मनिवहास्तरुणार्कभासा, मोदन्ति भक्तनिवहाश्चरणामृताशाः, श्रीशोणशैलभगवंस्तव सुप्रभातम्। कूजन्ति पक्षिनिवहा मधुरैः स्वनैस्त्वां, भ्राजन्ति पद्मनिवहास्तरुणार्कभासा, मोदन्ति भक्तनिवहाश्चरणामृताशाः, श्रीशोणशैलभगवंस्तव सुप्रभातम्। तिष्ठन्ति वैदिकशिखामणयः प्रहृष्टाः, त्वत्पूजनाय धृतमङ्गलवस्तुहस्ताः, नार्यश्च गायनपराः पुरतस्थितास्ते, श्रीशोणशैलभगवंस्तव सुप्रभातम्। तिष्ठन्ति वैदिकशिखामणयः प्रहृष्टाः, त्वत्पूजनाय धृतमङ्गलवस्तुहस्ताः, नार्यश्च गायनपराः पुरतस्थितास्ते, श्रीशोणशैलभगवंस्तव सुप्रभातम्। अरुणाद्रितले विहरन्तमुमा चरणाब्जयुगे विरमन्तमजम्, करुणाम्बुधिसदृदयान्तरगं रमणं शरणं व्रजमन्दमते। अरुणाद्रितले विहरन्तमुमा चरणाब्जयुगे विरमन्तमजम्, करुणाम्बुधिसदृदयान्तरगं रमणं शरणं व्रजमन्दमते। रमणीयगिरौ प्रवसन्तमुमा रमणाङ्घ्रियुगार्पितचिन्ततलम्, रमणं चितिसत्सुखवारिनिधौ रमणाख्यगुरुं ललये हृदये। वरुणालयवत्सुगभीरमनाः तरुणीजनकाञ्चनसंविमुख, तरुणेन्दुधरात्मभवो रमणो गुरुराडरुणाद्रितटे जयति। शरणागतसज्जनचित्तभवं मरणादिभयं हरताड्यगुण, अरणिद्रुममध्यगताग्निनिभं करणैस्त्रिभिराश्रयतं रमणम्। करुणामुदितामुखसद्गुणयुक्तरणिर्भववारिनिधे रमल, अरुणाद्रितले विहरञ्जयति स्मरणीयगुणो रमणः सततम्। करुणामुदितामुखसद्गुणयुक्तरणिर्भववारिनिधे रमल, अरुणाद्रितले विहरञ्जयति स्मरणीयगुणो रमणः सततम्। गायन्ति ये प्रतिदिनं तव सुप्रभातम्, विन्दन्ति सौख्यमिह बोधमयीं च दृष्टिम्। देहात्मभावविरताश्च विमुक्तमायाः, आनन्दचिद्रमणभो तव सुप्रभातम्। आनन्दचिद्रमणभो तव सुप्रभातम्। आनन्दचिद्रमणभो तव सुप्रभातम्।